अयं भदन्ताति। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। एवं मयि सुतं एकं समयं भगवा वाराणस्यं विहरति इसि पतने मिगदाये। तत्र खो भगवा पञ्चवग्गीये भिक्खु आमन्तेसि द्वेमे भिक्खवे अन्ता पब्बजितेन न सेविता अब्बा कतमे द्वे। यो चायं कामे सुकाम सुखल्लिकानुयोगो हिनो गम्मो पोथुज्जनिको अनरियो अनत्तसंहितो। यो चायं अत्तकीलमतानुयोगो दुःखो अनरियो अनत्थसंहितो। एते ते भिक्खवे उभो अन्ते अनुपगम्म मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्खुकरणी ज्ञानकरणी उपसमाय अभिज्ञाय संबोधाय निब्बानाय सम्मत्तति। कतमाच सा भिक्खवे मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्खुकरणी ज्ञानकरणी उपसमाय अभिज्ञाय संबोधाय निब्बानाय सम्मत्तति। अयमेव अरियो अट्टङ्गिको मग्गो सेयति इदं सम्मादिट्टि सम्मासङ्कप्पो सम्मावाचा सम्माकम्मन्तो सम्मा आजीवो सम्मावायामो सम्मा सति सम्मा समाधि। अयं को सा भिक्खवे मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्खुकरणी ज्ञानकरणी उपसमाय अभिज्ञाय संबोधाय निब्बानाय संवत्तति। इदं खोपनभिक्खवे दुःखं अरियसच्चं जातिपि दुःखा जरापि दुःखा व्याधिपि दुःखो मरणंपि दुःखं। अप्येहि संपयोगो दुःखो पियेहि विपयोगो दुःखो यं पिच्छं न लभति तंपि दुःखं। संखित्तेन पञ्चोपादानकन्दा दुःखा। इदं कोपनभिक्खवे दुःखसमुदयं अरियसच्चं यायं तन्ना पूनो भविका नन्दिरागसहगता तत्र तत्राभिनन्दिनी शय्यते इदं कामतन्ना भवतन्ना विभवतन्ना। इदं कोपनभिक्खवे दुःखनिरोधं अरियसच्चं
यो तस्सा एव तन्नाय अशेष विराग निरोधो चागो पटिनिस्सगो मुत्ति अनालयो इदं खोपन विक्खवे दुःख निरोधगामिनी पटिपदा अरिय सच्चं अयमेव अरियो अट्ठंगिको मग्गो सह्यते इदं सम्मा दिट्ठे सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सति सम्मा समाधि इदं दुःखं अय सच्चन्ति मे विक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि इदं तं खोपनिदं दुःखं अरिय सच्चं परिज्ञेयन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तं खोपनिदं दुःखं अरिय सच्चं परिज्ञातन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि इदं दुःखसमुदयं अरिय सच्चन्ति मे विक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तं खोपनिदं दुःखसमुदयं अरिय सच्चं पहातब्बन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तं खोपनिदं दुःखसमुदयं अरिय सच्चं पहीनन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि इदं दुःखनिरोधं अरिय सच्चन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तं खोपनिदं दुःखनिरोधं अरिय सच्चं सच्छिकातब्बन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तं खोपनिदं दुःखनिरोधं अरिय सच्चं सच्छिकतन्ति मे भिक्खवे उब्बे अननुसुते सुधम्मेषु चक्खुं उदपादि
જ્ઞાનં ઉદપાદિ, પાણ્યા ઉદપાદિ, વિદ્યા ઉદપાદિ, આલોકો ઉદપાદિ. ઇદં દુઃખ નિરોધગામિની પટિપદા અરિય સચ્છંતિ મે વિખવે. સંખોપનિદં દુઃખ નિરોધગામિની પટિપદા અરિય સચ્છં ભાવે તબ્બંતિ મે વિખવે. ઉબ્બે અનનુસુતે સુદમ્મેસુ ચક્કું ઉદપાદિ, જ્ઞાનં ઉદપાદિ, પાણ્યા ઉદપાદિ, વિદ્યા ઉદપાદિ, આલોકો ઉદપાદિ. તંખોપનિદં દુઃખ નિરોધગામિની પટિપદા અરિય સચ્ચં ભાવિતંતિ મે ભિક્ખવે. ઉબ્બે અનનુસુતે સુદમ્મેસુ ચક્કું ઉદપાદિ, જ્ઞાનં ઉદપાદિ, પાણ્યા ઉદપાદિ, વિદ્યા ઉદપાદિ, આલોકો ઉદપાદિ. યાવતિ વંચ મે ભિક્ખવે ઇમેસુ ચતુસુ અરિય સચ્ચેસુ એવં તિ પરિવઠ્ઠં દ્વાદશાકારં યથા ભૂતં જ્ઞાનદાસનં નસુ વિશુદ્ધં અહોસિ નેવતાવાહં ભિક્ખવે. સદેવ કે લોકે સમારકે સબ્રહ્મ કે સસમન બ્રહ્મણ્યા પજાય સદેવ મનુસાય અનુત્તરં સમ્મા સંબોધિ અભિસંબુદ્ધો પચ્ચન્યાસિ. યતો ચખો મે ભિક્ખવે ઇમેસુ ચતુસુ અરિય સચ્ચેસુ એવં તિ પરિવઠ્ઠં દ્વાદશાકારં યથા ભૂતં જ્ઞાનદાસનં સુવિશુદ્ધં અહોસિ અથાહં ભિક્ખવે. સદેવ કે લોકે સમારકે સબ્રહ્મ કે સસમન બ્રહ્મણ્યા પજાય સદેવ મનુસાય અનુત્તરં સમ્મા સંબોધિ અભિસંબુદ્ધો પચ્ચન્યાસિ. જ્ઞાનં સપન મે દર્શનં ઉદપાદિ અકુપ્પા મે ચિત્તો વિમુક્તિ અયમંતિ મા જાતિ નથિ દાની પુનભવોતિ. ઇદમોચ ભગવા અત્તમના પંચવગ્ગીય ભિક્ખુ ભગવતો વાસિતં અભિનંદુંતિ. ઇમસ્મિન સપન વૈયાકરણસ્મિન વન્યમાને આયસ્મતો કુંડન્યસ વિરજં વીતમલં ધમ્મચક્ખું ઉદપાદિ. જ્ઞાનં સપન મે ઉદપાદિ અકુપ્પા મે ચિત્તો વિમુક્તિ અયમંતિ મા જાતિ નથી દાની પુનભવોતિ. એતેન સચ્ચ વચ્ચેન સોત્થિતેઓ દુસાબ્બદા. એતેન સચ્ચ વચ્ચેન સબ્બદુઃખાભયારોગા વિનાશતુ
एतेन सच्चवत्सेन होतु ते जयमंगलं ते। संसारे ससरन्तानं सब्बदुख विनाशके सत्तदम्मे च बुज्जंगे मारसेनाप्पमद्दिनो उज्जित्वा एपि मित्तानि तिभवा मुत्ताहि उत्तमा अजातिमजरा व्याधिं अमतं निब्बयं गता एवमादि गुणोपेतं अनेकगुणसङ्गं ओषधं व इमं मन्तं बुज्जङ्गन्तं भणामहे। बुज्जङ्गो सति सङ्खातो धम्मानं विचयो तथा विरियं प्रीतिपस्सद्धि बुज्जङ्गास् ततोपरि समादुपेक्षा बुज्जङ्गा सत्ते ते सर्वदासिना मुनिना सम्मदख्याता भाविता बहुलीकता सम्मतन्ति अभिज्ञाय निब्बानाय सबोधिया। एतेन सच्चवत्सेन सुत्थिते होतु सर्वदा एकस्मिन् समये नातो मुग्गलानं च कस्सपं गिलाने दुःखिते दिश्वा बुज्जङ्गे सत्तदेशै तेऽपि त्वमभिनन्दुत्वा रोगामुञ्चेषु तं कने। एतेन सच्चवत्सेन सुत्थिते होतु सर्वदा एकदा धम्मराजापि गीलन्येनाभिपीलितो चुन्दत्थेरेण तं एव भणापितवान् सादरं सम्मोदितवान् आबाध तम्मा उट्ठासितानसो। एतेन सच्चवत्सेन सुत्थिते होतु सर्वदा पहिणाते च आबाधा तिन्नन्नं पीमहेशिनं मग्गाहता किलेशाव पत्तानुपत्तिदं मतं। एतेन सच्चवत्सेन सुत्थिते होतु सर्वदा एतेन सच्चवत्सेन सर्वदुःखा विनाशतु। एतेन सच्चवत्सेन सर्वभया विनाशतु। एतेन सच्चवत्सेन सर्वरोगो विनाशतु। महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमीशवा पत्तो सम्बोधिमुत्तमम्। एतेन सच्चवत्सेन होतु ते जयमङ्गलं जयन्तो बोधिया मूले
సఖ్యానం నందివాడ్డును ఏవం తుయ్యం జయోహంతు జయస్సు జయమంగళం సకత్వా బుద్ధరతనం ఓషధం ఉత్తమం వరం హితం దేవమనుసానం బుద్ధతేజేన సోత్థిన నసంతు బద్ధవా సభ్యే దుఃఖా ఉపశమయంతు తే సకత్వా ధమ్మరతనం ఓషధం ఉత్తమం వరం పరిలాపశమనం ధమ్మతేజేన సోత్థిన నసంతు బద్ధవా సభ్యే భయా ఉపశమయంతు తే సకత్వా సంగరతనం ఓషధం ఉత్తమం వరం ఆహునేయం పాహునేయం సంగతేజేన సోత్థిన నసంతు బద్ధవా సభ్యే రోగా ఉపశమయంతు తే నఖత్తయఃభూతానం పాపగ్రహ నివారణం పరితస్సానుభావేన హంతో సభ్యే ఉపద్ధవే యం దున్నిమిత్తం అవమంగళం చ యో చామనాపో సగుణస్సద్దో పాపగ్రహో దుస్సుపినన్నకంతం బుద్ధానుభావేన వినాశమెంతు యం దున్నిమిత్తం అవమంగళం చ యో చామనాపో సగుణస్సద్దో పాపగ్రహో దుస్సుపినన్నకంతం ధమ్మానుభావేన వినాశమెంతు యం దున్నిమిత్తం అవమంగళం చ యో చామనాపో సగుణస్సద్దో పాపగ్రహో దుస్సుపినన్నకంతం సంఘానుభావేన వినాశమెంతు.